జై గురుదత్త అందరికీ అండి ఇప్పుడు నేను విష్ణుదత్తకృత దత్తస్తోత్రం చదువుతున్నాను ఈ దత్తస్తోత్రం మనకి ఎలా వచ్చిందంటే పూర్వం అత్రి అనశీల పుత్రుడైన మన దత్తాత్రేయ స్వామి వారిని స్మరిస్తూ విష్ణుదత్తుడు ఈ స్తోత్రాన్ని చేశారు ఇప్పుడు నేను అది చదువుతాను విష్ణుదత్తకృత దత్తస్తోత్రం దత్తాత్రేయం హరిం కృష్ణం ఉన్మాదం ప్రణతో స్మహం आनन्ददायकं देवं मुनिबालं दिगम्बरं पिशाचरूपिणं विष्णुं वन्देऽहं ज्ञानसागरं योगिनं भोगिनं नग्नम् अनसूयात्मजं कविं भोगमोक्षप्रदस्येमं सर्वदेवस्वरूपिणम् उरुक्रमं विशालाक्षं परमानन्दविग्रहम् वरदं देवदेवेशं वन्दे कार्तवीर्यवरप्रदं नानारूपदरं हृद्यं भक्तचिन्तामणिं गुरुं विश्ववन्द्यपदाम्बोजं योगिरुत्पद्मवासिनं प्रणतार्तिहरं गूढं कुत्सिताचारचेष्टितं मिताचारं मिताहारं भक्षाभक्षविवर्जितम् सिद्धसाधकसंसेव्यं कपिलं कृष्णपिङ्गलं विप्रवर्यं वेदविदं वेदवेद्यं वियसमं पराशक्तिपदाश्लिष्टं राज्यराज्यप्रदं शुभं शुभदं सुन्दरग्रीवं सुशीलं शान्तविग्रहम् योगिनं रामया स्पष्टं रामा रामं रमाप्रियं वीरं वरेण्यवृषभं वृषाचारं वृषप्रियं अलिप्तमनगं मेद्यम् अनादिमगुणं परम् अनेकमेकमीशानाम् अनन्तमनिकेतनम् अद्य क्षमसुरारातिं शमं शान्तं सनातनं गुह्यं गभीरं गहनं गुणज्ञं गह्वरप्रियं श्रीदं श्रीशं श्रीनिवासं श्रीवत्साङ्कं परायणं जपन्तां जपतं वन्द्यं जयन्तं विजयप्रदम् <laughs> जीवनं जगतस्से सेतुं जानानां जातवेदसं यज्ञमिज्ञं यज्ञभुजं यज्ञेसं याजकं यजुः यष्टारं फलदं वन्दे साष्टाङ्गं परयामुदा जय गुरु दत्ता श्री गुरु दत्ता जय गुरु दत्ता श्री गुरु दत्ता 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 अवधूत चिंतन गुरुदेव दत्त वल्लभ गुरुदेव दत्त नृसिंहयति वर गुरुदेव दत्त सद्गुरु साई गुरुदेव दत्त स्वामी समर्थ गुरुदेव दत्त प्रभुवा गुरुदेव दत्त अनगा दत्ता पाहि माम् अनगा दत्तार क्षमाम् अनगा दत्ता पाहि माम् अनगा दत्तार क्षमाम् अनगा दत्ता पाहि माम् अनगा दत्तार क्षमाम् अनगा दत्ता पाहि माम् अनगा दत्तर क्षमां दत्त दिगम्बर दत्त दिगम्बर श्रीपादवल्लभ दत्त दिगम्बर दत्त दिगम्बर दत्त दिगम्बर सिंहसरस्वति दत्त दत्त दिगम्बर दत्त दिगम्बर गुरुदेव दत्ता दत्त दिगम्बर अनगा दत्ता पाहि माम् अनगा दत्ता रक्षमं जय गुरुदत्त सर्वं दत्तार्पणमस्तु अवधूतचिन्तने श्रीगुरुदेवदत्त